प्रदक्षिण पदे पदे पापोहं पापकर्माहं पापात्तापापसंभव राहिमां कुर्यादेव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षगणाधिप అందరూ కూడా నమస్కారం చేసి చెప్పండి వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వ కార్యేషు సర్వదా ఈశ్వరాన్ని అనేక ప్రార్థన నమస్కారాన్ని సమర్పయామి ఒకసారి మళ్ళీ పీఠ వేయండి సార్ सर्वाग्रेवैनं देवता विरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविति ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवेदिवेरमस्कुर्यान्नाश्लीलं ये देता एव देवता प्रीणाति पर्याप्त्या अनन्तरायाय सर्वस्तोमोति रात्रौ तपमात् भवति सर्वस्याप्ते सर्वस्य हिते सर्वमेव तेन आप्नोति सर्वं जयति शतं जीव शरदो वर्धमानित्यपनिकमो भवति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घसुमङ्गली भव जन्म सावित्री भव अखण्डलक्ष्मी प्रसाद सिद्धिरस्तु चिरञ्जीव चिरञ्जीव सुखी भव हेरंबाय महाबृहति पत्रं पूजयामि लंबोदराय महाबिंबपत्रं पूजयामि ओम त्रिरदाननाय महादूर्वापत्रं पूजयामि धूमकेतवे नमः सत्तूरपत्रं पूजयामि बृहते नमः बद्रीपत्रं समर्पयामि ओम अपवर्गदाय नमः अपामार्गपत्रं पूजयामि ऐमातराय नमः तुलसीपत्रं पूजयामि ओम चिरंतनाय नमः च्यूतपत्रं समर्पयामि कपिलाय नमः करवीरपत्रं समर्पयामि विष्णुस्तुताय नमः विष्णुक्रांतपत्रं समर्पयामि एकदंताय नमः दार्वीपत्रं समर्पयामि अमलाय नमः अमलकीपत्रं समर्पयामि महते नमः मरुवगपत्रं समर्पयामि ओम सिंधूराय नमः सिंधुवारपत्रं समर्पयामि गजाननाय नमः जातिपत्रं समर्पयामि गंडगलन्मदाय नमः गंडकीपत्रं समर्पयामि शंकरप्रियाय नमः शमीपत्रं समर्पयामि ओम भृंगराजत्कटाय नमः अश्वत्थपत्रं समर्पयामि अर्जुनदंताय नमः अर्जुनपत्रं समर्पयामि अर्कप्रभाय नमः अर्कपत्रं समर्पयामि ओम विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः भद्रं पश्येमाक्षशरीत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्ति शान्ति शान्तिः ओम शांति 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 ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षशरीत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु गणादेवीं पूर्वमुच्चार्य वर्णादेवीं तदनन्तरम् अनुस्वारत्परतरः अर्धेन्दलसितं तारेण रुद्धम् एतत्तौ मनस्वरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः विजुर्गा మన వినాయక చవితిని జరుపుకుందాము. ఎలాంటి అవహేళన పరంగా ఉండే పాటలు కానివ్వండి, నృత్యాలు కానివ్వండి, ప్రదర్శనలు కానివ్వండి మన బొమ్మల దగ్గర పెట్టుకోకుండా చాలా సాంప్రదాయంగా మన హిందూ ధర్మాన్ని పాటిస్తూ చక్కగా ఈ వినాయక చవితి 9 రోజులు కూడా జరుపుకుందాము. దానికి సహకరించాల్సిందిగా ప్రతి ఒక్కరికి కోరుకుంటున్నాను. ముఖ్యంగా యువత అందరికీ కోరుకుంటున్నాను. మీ అందరికీ కూడా మరొక్కసారి వినాయక చవితి శుభాకాంక్షలు.